अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। तमिलनाडुराज्यस्य द्वितीये दिने प्रधानमन्त्री नरेन्द्र मोदी प्रसिद्धस्य चोल सम्राज्ञः राजेन्द्रचोलस्य स्मृतौ अद्य पणकं प्रकाशयेत्। सममेव आदितिरुवथिरीत्याख्ये महोत्सवे अपि सहभागितां कुर्यात् प्रधानमन्त्री मोदी। प्रधानमन्त्री नरेन्द्र मोदी प्रातः 11 वादने आकाशवाण्याः मन की बात इत्येतेन कार्यक्रमेण देशविदेशवासिभिः समं निजविचारान् संविभाजयेत्। दूरदर्शनस्य सकलाभिः वाहिनीभिः कार्यक्रमस्य भवेत् सजीवं प्रसारणम्। थाईलैंड काम्बोडिया सीमायां प्रवर्तमानः संघर्षः। देशद्वयेन परस्परम् अन्ताराष्ट्रिय विधेः उल्लङ्घनारोपः प्रदर्शितः। तावत् ट्रम्प इत्येतेन थाईलैंड काम्बोडिया इति देशद्वयं सञ्चेतितवान्। उक्तवान् युद्धावरोधः नैव चेत् व्यापारः अपि नैव। मैनचेस्टर क्रिकेट निकष प्रतियोगितायां शुभमन गिल केएल राहुल इत्येताभ्यां खेलिता शतकीया पालिः। स्पर्धायाः चतुर्थे दिने भारतेन क्रीडकद्वयस्य हानिपुरस्सरम् अर्जिताः 74,100 धावनाङ्काः। अन्ते तावत् मध्यप्रदेश गुजरात राजस्थान राज्येषु अत्यधिकवृष्टेः सञ्चेतना। ऋतुविज्ञान विभागेन आगामि दिनत्रये पूर्वोत्तर भारते प्रचण्डवर्षायाः प्रकाशिता संभावना। प्रवाहि वार्तानाम् अनन्तरम् इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी तमिलनाडुराज्यस्य यात्रायामस्ति। तावत् तमिलनाडुराज्यस्य निजयात्रायाः द्वितीये दिने अद्य प्रधानमन्त्री नरेन्द्र मोदी प्रसिद्धस्य चोल सम्राज्ञः राजेन्द्रचोलस्य स्मृतौ एकं पणकं प्रकाशयेत्। सममेव असौ आदितिरुवथिर् इत्याख्ये महोत्सवे अपि सहभागितां कुर्यात्। प्रधानमन्त्री नरेन्द्र मोदी गतदिने ब्रिटेन मालदीव देशयोः यात्रां सम्पाद्य स्वदेशं प्रत्यागतः। तावत् मालदीव देशात् प्रधानमन्त्री तमिलनाडुराज्यस्य तूतीकोरिन् स्थलं प्राप्तवान्, यत्र तदीयं स्वागतं तमिलनाडुराज्यस्य राज्यपालः, मुख्यमन्त्री अथ अन्ये अपि वरिष्ठाः गणमान्याः कृतवन्तः। मालदीव देशात् स्वदेशं सम्प्राप्य प्रधानमन्त्री नरेन्द्र मोदी तमिलनाडुराज्यस्य तूतीकोरिन् इत्याख्ये विमानपत्तनस्थले नवनिर्मितस्य स्थात्रभवनस्य उद्घाटनं कृतवान्। एतस्य भवनस्य निर्माणं 4.5 कोटि मूल्येन सञ्जातमस्ति। एतद् विमानपत्तनस्थात्रभवनं यद्धि प्रायः भूयोऽपि 317,000 वर्गमीटर् मिते व्यापृते क्षेत्रे विस्तृतम् अस्ति। एतस्मिन् स्थात्रभवने स्थानीयकलासंस्कृत्योः विशेषतया समावेशनमस्ति। साम्प्रतम् अत्र विमानपत्तनस्थले वर्षावधौ 20 लक्षाधिकं यात्रिणः सारल्येन गमनागमनं कर्तुं शक्नुवन्ति। एतदतिरिच्य प्रधानमन्त्री नरेन्द्र मोदी तमिलनाडुराज्याय आहत्य 4.45 कोटि राशिसंवलितानाम् अन्यासामपि विकासपरियोजनानाम् उद्घाटनं शिलान्यासं च विहाय उपहारत्वेन प्रदत्तवान्। सहैव प्रधानमन्त्री मोदी चिदम्बरनार इत्येतस्मिन् पोते नॉर्थ कार्गो बर्थ 3 इत्येतस्य अपि उद्घाटनं कृतवान्। एतासु परियोजनासु रेलक्षेत्रीयं परियोजनात्रयं, मार्गपरियोजनाः च सम्मिलिताः सन्ति। युगपदेव प्रधानमन्त्री नरेन्द्र मोदी तत्र प्रमुख विद्युत् पारेषण परियोजनायाः अपि आधारशिलां स्थापितवान्। कार्यक्रमं सम्बोधयन् प्रधानमन्त्री कथितवान् यत् विकसित भारताय विकसितं तमिलनाडु राज्यमपि आवश्यकमस्ति। इंफ्रास्ट्रक्चर और एनर्जी ये किसी भी स्टेट के डेवलपमेंट की
बैकबोन होते हैं। इन 11 इयर्स में इंफ्रा और एनर्जी पर हमारा फोकस ये बताता है कि तमिलनाडु का विकास हमारी कितनी बड़ी प्रायोरिटी है। आज की सभी परियोजनाएं भी तूतुकुड़ी और तमिलनाडु को कनेक्टिविटी, क्लीन एनर्जी और नई अपॉर्चुनिटीज का हब बनाएगी। इतः पूर्वं प्रधानमंत्री नरेंद्र मोदी गतदिने मालदीव देशस्य 6तमे स्वतन्त्रता दिवस समारोहे मुख्यातिथित्वेन सहभागितां कृतवान्। माले इत्यत्र आयोजिते मुख्य समारोहे सैन्यपदत्राणं समेत्य सांस्कृतिककार्यक्रमाः अपि प्रस्तुतं गताः। अवधेयं यत् भारतस्य मुख्य भूभागतः प्रायः 1200 किलोमीटर मितम् एव दूरं स्थितः मालदीव देशः भारतेन समं सुदृढं सम्बन्धं सन्धत्ते। अतः भारतं मालदीव देशस्य सकलविधं विकासम् आलक्ष्य सततं सहयोगं करोति। अत्रान्तरे मालदीव देशस्य राष्ट्रपतिः मोहम्मद मोइज़ु इत्येषः प्रधानमन्त्रिणः नेतृत्वं प्रशंसितवान्। तत्रैव मालदीव देशस्य यात्रावधौ तत्रत्यः उपराष्ट्रपतिः हुसैन मोहम्मद लतीफ इत्येषः अपि प्रधानमन्त्रिणा नरेंद्र मोदी इत्येतेन समं मेलनं कृतवान्। नेतृद्वयेन मिथः सम्बन्धान् समेत्य विभिन्नेषु प्रकरणेषु चर्चा कृता। तावत् प्रधानमन्त्री नरेंद्र मोदी कथितवान् यत् एषा चर्चा भारत मालदीव मित्रतायाः प्रमुखस्तम्भेषु केन्द्रिता अवर्तत, या हि खलु देशयोः वासिनां कृते लाभप्रदा भविष्यति। प्रधानमन्त्री नरेंद्र मोदी अद्य प्रातः 11 वादने मन की बात इत्येतस्य कार्यक्रमस्य माध्यमेन देशवासिभिः समं निजविचारान् संविभाजयेत्। अद्य तावत् आकाशवाण्याः मासिककार्यक्रमस्य 24,100 भागः प्रसारितः भवेत्। कार्यक्रमः एषः आकाशवाणी दूरदर्शनयोः समस्तकेन्द्रेभ्यः अन्तर्जालफलकेभ्यः दूरभाषीयतन्त्रांशेन च प्रसारितः स्यात्। हिन्द्यां प्रसारणात् परम् एतस्य कार्यक्रमस्य क्षेत्रीयभाषासु अपि प्रसारणं यथासमयं जायेत। अवधेयं यत् कार्यक्रमस्य एतस्य प्रसारणं प्रतिमासम् अन्तिमे रविवासरे भवति। संस्कृत प्रचार प्रसारार्थं समाजस्य सर्वे अपि वर्गाः विविधमञ्चेषु समानरीत्या प्रयतन्ते, यत्र महिलानामपि विशिष्टं योगदानम् अस्ति। शास्त्रादि संरक्षात् पुरस्सरं महिलाः स्त्रियः वा संस्कृतं पूर्वमपि सेवितवत्यः साम्प्रतमपि सेवमानाः इति अस्मदीय सहयोगिना डॉक्टर नारायण दत्त मिश्रेण CDAC बेंगलुरु इत्यस्य कार्यरतया सिंचना भट्ट इत्येतया सह साधितः लघुसंवादः एषः भवद्भिः अनुशीलनीयः। मया सह महिला वाक्यार्थसभायां यया भागः गृहीतः सा अस्ति। जानीमः तया सह एव परिचयं कुर्मः। PhD यद्विद्यते तद् राष्ट्रीयसंस्कृत यूनिवर्सिटी इत्यत्र क्रियमाणं विद्यते। अद्वैतवेदान्तं मम शास्त्रं विद्यते, तत्र मया विशिष्य अध्ययनं कृतं विद्यते। अपि च तेन साकं प्रकृते सीडाक् इत्यत्र संस्थायां मया लिङ्ग्विस्टिक् रूपेण कार्यं क्रियमाणं विद्यते। बहु सम्यक्। अत्र मुख्यतः महिला वाक्यार्थसभायां भवत्याः विषयः कः आसीत्, प्रतिपादनं किम् आसीत्? मम विषयस्तावदासीत् प्राभाकराणां यः आख्यातिवादः विद्यते तन्निरूपणम् इति। तत्र भामतीकाराः ये सन्ति तेषां ग्रन्थे यः आख्यातिवादः निरूपितः विद्यते सौगतमतस्य खण्डनपुरस्सरं सः विचारः मया तत्र निरूपितः। लोके यावन्तश्च प्रत्ययाः सन्ति तेषां सर्वेषां प्रमात्वमेव विद्यते, तत्र भ्रमः इति न कोऽपि विद्यते इति निरूपणं मया अद्य तत्र कृतं विद्यते। अस्तु। वस्तुतः महिलोत्थानपरेण लक्ष्येण सह नाम एतादृशानि आयोजनानि भवन्ति, यथा महिला वाक्यार्थसभायाः आयोजनं यथा जायमानम् अस्ति, नाम जातमेव। भवत्याः अनुसारेण एतस्मिन् सन्दर्भे नाम एतस्य लक्ष्यम् एतत् एव अस्ति वा अथवा इतोपि नाम किमपि अन्यत्? महिलायाः उत्थानमित्यः विचारः अस्ति, सः अस्माकं परम्परायां
पूर्वकालारभ्य एव अस्ति इति वक्तुमिच्छामि। यतोहि अस्माकं वेदपरम्परां पश्यामः चेत् मैत्रेयी गार्गी इत्यादयः याः ब्रह्मवादिन्यः आसन् तासां परम्परा या विद्यते तत्र शास्त्राध्ययनं वेदाध्ययनम् इत्यादिकं चलति स्मैव। प्रकृते कालपरम्परायां तस्य विच्छित्तिः जाता। तथापि एकमत्र उल्लिखितुम् इच्छाम्यहं, शङ्कराचार्यमण्डनमिश्रयोः या चर्चा जाता आसीत् तत्र निर्णायकत्वेन मण्डनमिश्रस्य पत्नी उभयभारती एव आसीत् इत्यतः महिलानां प्रभावः अपि च महिलानां योगदानं यद्विद्यते शास्त्रस्य कृते तत् पूर्वारभ्य आसीदेव। कालक्रमेण अस्माकं शिक्षापरम्परा या विद्यते तत्र काचित् त्रुटिः आगता इत्यतः तस्य विच्छेदः जातः। किन्तु प्रकृते पुनः तत्कार्यं सर्वत्र संस्कृतज्ञैः क्रियमाणं विद्यते इति सन्तोषस्य विचारः अस्ति। भवती सीडेक् इत्येतेन अपि नाम इत्येतया संस्थया सम्बद्धा, तत्र किं कार्यं करोति? संस्कृतसम्बद्धं किं कार्यम्? अहं तत्र लिङ्ग्विस्टिक् इत्युक्तौ भाषाविज्ञानिरूपेण कार्यं कुर्वती अस्मि। तत्र प्रकृते यद् AI डेवलप् जायमानं विद्यते तत्र संस्कृतस्य किञ्चित् न्यूनता विद्यते। इत्युक्तौ संस्कृतभाषा तत्र बाहुल्येन न प्राप्यमाणा विद्यते अन्तर्जाले तावत्। तस्य कृते यद् डेटा अपेक्षितम् अथवा AI द्वारा यद् ट्रान्स्लेशन् भाषानुवादः यः कृतः विद्यते सः समीचीनो वा न वा इति अस्माभिः मानवैः एकवारं दृष्ट्वा तस्य समीकरणं कर्तव्यमस्ति। तत्र मया प्राधान्येन प्रकृते कार्यं क्रियमाणं विद्यते। तत्र ChatGPT अथवा AI द्वारा यत्किमपि आगतं स्यात् समक्षं भविष्ये तत् भवदीयसंस्थया विशिष्य नाम अचिरात् करिष्यते। तत्र प्रकृते तावत् सद्यः एव तिरुपतौ एकं वर्क्शाप् आसीत् सीडाक् तः। तत्र एकं रिसर्च् पेपर् सब्मिट् कृतमस्ति। इत्युक्तौ वेदान्त डिबेटर् इत्येकम् AI निर्मीयमाणमस्ति। तत्र वेदान्तस्य यदि प्रश्नाः दीयन्ते चेत् यद् AI विद्यते तस्य कृते तस्य प्रश्नस्य कृते यानि उत्तराणि अपेक्षन्ते तादृशाम् उत्तराणां योगदानं तावत् प्रकृते AI द्वारा अपि क्रियमाणं विद्यते। तद् आरब्धं विद्यते तत्र। अस्तु एवम्, अस्तु, धन्यवादाः। तर्हि एषा आसीत् सिञ्चना या ज्ञापितवती यत् महिलावाक्यार्थसभायाः उद्देश्यं किमस्ति अथ सीडेक् इत्यतः नाम सम्बध्य किं किं कार्यं विशिष्य करोति इति। सहैव समाजे संस्कृते च क्षेत्रे महिलानां समुचितस्थानविषये तावत् कविकुलगुरुकालिदास संस्कृतविश्वविद्यालयस्य शोधच्छात्रा अपि स्वानुभवख्यापनं विहितवती। पश्यन्तु एतत् वक्तव्यपरं दृश्याङ्कनाङ्कनम्। व्याकरणशास्त्रे अधुना अध्ययनं MA पर्यन्तम् आचार्यपर्यन्तं समाप्तमस्ति। विदुषः कार्तिकभागवतः सविधे मया शास्त्रम् अधीयमानं वर्तते। तथैव नगरपरीक्षाः अपि प्रदीयमानाः सन्ति। व्याकरणमिति शास्त्रमादाय अधुना अध्ययनं करिष्यते। एवञ्च विद्यावारिधिः अपि सम्पाद्यते। अत्र विश्वविद्यालयस्य अस्माकं महती कृपा वर्तते। किञ्च केन्द्रीयसंस्कृतविश्वविद्यालयेनापि इयती महती सभा आयोजिता इति अस्माकं सौभाग्यम्। आविश्वं समागताः अत्र जनाः ये मिलिताः तैः साकम् अस्माकम् अनुभवः अतीव सुन्दरः आसीत्। किञ्च आभारतं कथं संस्कृतिः वर्तते इति अत्रापि नेपालदेशे अस्माभिः तैः साकं दृष्टम् इति अतीव मनोरमम् इति अस्माकम् अनुभवः। एवञ्च एतावता बह्व्यः वाक्यार्थसभाः मया कृताः सन्ति, नाम राज्यस्तरीयाः राष्ट्रस्तरीयाः अपि। तथैव गुरुकृपया अस्माकं विश्वविद्यालये गुरुकुलपक्षतः तथैव अन्यतरापि राज्येषु राष्ट्रीयस्थलेषु अपि वाक्यार्थसभाः याः आयोज्यन्ते तत्र अस्माकं सम्यक् सहभागः भवति। स्त्रीणां विषये यः विचारः अन्येषाम् आसीत् तैः वाक्यार्थः अथवा शास्त्राध्ययनं न क्रियते इति तद्विषये कदाचित् एवं वक्तुम् अधुना शक्यं यत् सर्वत्रैव स्त्रीषु अपि शास्त्रप्रवृत्तिः अस्ति, किञ्च ताः अपि सम्यक्तया प्रतिपादयितुं शक्नुवन्ति इति आभारतम् आगताः याः महिलाः तासां वाक्यार्थश्रवणेन नूनमेव समेषाम् अनुभवः अत्र स्यादिति मन्ये। प्रियाः वीक्षकाः, संस्कृतसंवलितस्य साप्ताहिकस्य वार्तावलीति कार्यक्रमस्य पुनः प्रसारणं भवन्तः अद्य प्रातः 7:30 द्रष्टुं शक्नुवन्ति इति माहि विस्मरन्तु। तीर्णा पण्डिताः परे मुखजलरुहतेजो नाभिपद्मावकाशम् श्रीवैद्यनाथाय नमः शिवाय नमः शिवाय। एतेन सहैव वार्ता संस्करणमेतत् सम्पद्यते। अधुना अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।